साई जो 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 साई తోటలు పెంచినా మూగ జీవులను ప్రేమించినావు మండు టెండలో మధురా గలనిది నీవు కాంతి కాంతిరేఖలో నీవు అఖిలాండ కోటి ఓ సాయి జగములను నేలి అలసి i सदा निम्बवृक्षस्य मूलाधिवासं सुधाविणं धिक्तमप्य प्रियन्तं तरुं कल्पवृक्षाधिकं साधयन्तम् न मामीश्वरं सा मामेश्वरम् सद्गुरु सा శక్తిపుడా శక్తి రూపురా శివ శక్తి రూపుర నిలయ మే నాకు దైవ సన్నిధి నీ ఆలయమే నాకు దైవ సన్నిధి నీ పాదాలే నాకు शरणगति साई शरणगती शक्तिरूपपुडा शिवशक्तिरूपुडा నిలవాలని నీతో మాట్లాడాలని మాదల ఓ సాయి నీ ఒడిలు కూర్చుని నా వేదనా చెప్పుకు वङ्गीपादाली शरणगी नागु शरणगी शा నేను కావలిగా ఉండాలని నీ వారం వెలుపన నేను కావలిగా ఉండాలని నీ సేవలు చేయాలని నా కోరిక సాయిషామే నిరతము నలుచేయాలనీ నా కోరికా లోకnayకా సర్వరక్షకా లోకnayకా సర్వరక్షకా ఆపద్ పాదాలి శరణాగతి నాకో శరణాగతి

सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुं स्वभक्तेच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं सा साई नाथम् श्री साई स कृपानिधे युष्मत्पादरजः प्रभावमतुलं। धातापि वक्ताक्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तेच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं साई नाथम् अखिलनृणां प्रभावमतुलं धातापि वक्ताक्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तेच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं सायिनाथम् श्रीसाई स कृपानिधे अखिलनृणां सर्वार्धसिद्धिप्रद धातापिवक्ताख्यमाह दद्भक्त्याशरणं वक्ताक्षमाः दद्भक्त्या कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तेच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं साई नाथम् श्री साई स कृपानिधे अखिलनृणां सर्वार्धसिद्धिप्रदा युष्मत्पादरजःप्रभावमतुलं धातापि वक्ताक्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तिच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं साईनाथम् श्री साई स कृपानिधे अखिलनृणां धातापि वक्ता क्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तेच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं सा श्री साई श्रीसाई अखिलनृणां युष्मत्पादरजः प्रभावमतुलं धातापि वक्ताक्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम तदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तेच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं सायिनाथम् त्रिसाईसकृपानिधे अखिलनृणां सर्वार्धसिद्धिप्रद युष्मत्पादरजःप्रभावमतुलं धातापि वक्ताक्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तेच्छयामानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं साई नाथम् श्री साई स कृपानिधे अखिल नृणां सर्वार्धसिद्धिप्रधयुष्मत्पादरजःप्रभावमतुलं धातापि वक्ताख्यमाह। दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुम् स्वभक्तिच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं साई नाथम् श्री साई स युष्मत्पादरजः अखिलन्दृणां धातापि वक्ता क्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम सदा सत्स्वरूपं चिदानन्दकन्दम् जगत्सम्भवस्थानसंसारहेतुं स्वभक्तेच्छया मानुषं दर्शयन्तम् नमामीश्वरं सद्गुरुं सा साई नाथम् सकृपानिधे अखिलनृणां युष्मत्पादरजः प्रभावमतुलं धातापि वक्ताक्षमाः दद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलान्नान्यच्छरण्यं मम